परिभवग्नमभीष्टदोहं तीर्थास्पदं शिवविरञ्चिनुतं शरण्यं भृत्यार्तिहं प्रणतपालभवाब्धिपोतं वन्दे महापुरुषते चरणारविन्दं वन्दे महापुरुषते चरणारविन्दम्। वेदस्तुतेः यह द्वितीयः श्लोकः तद्विषये तस्य या श्रीधरस्वामिनः टीका वर्तते तस्य सारांशस्य विषये च गतदिने प्रतिपादितम्। अद्य वेदस्तुतेः यः प्रथमः श्लोकः तदुपरि विचारः करिष्यते। वेदस्तुति नामके अध्याये तृतीयात् श्लोकात् त्रयोदशं श्लोकं यावत् वेदस्तुतेः भूमिका वर्तते। अत्र उक्तं यत् जीवानां भोगार्थं सृष्टिः भवति, अतएव भगवता जीवेभ्यः बुद्धिन्द्रिय मनः प्राणाः दत्ताः। एषः सिद्धान्तः वर्तते। अयं सिद्धान्तः कस्यचिद् एकस्य पुरुषस्य नास्ति। यदि केनचित् एकेन पुरुषेण प्रवर्तितः भवेत् अयं सिद्धान्तः, तर्हि तत्र सन्देहस्य अवसरः अस्ति। किन्तु अग्रे शुकः वदति सैषा ह्युपनिषद ब्राह्मी ब्रह्मपरा एताया उपनिषद वर्तते। इदं यत् रहस्यं वर्तते, अयं यः सिद्धान्तः वर्तते, सः पूर्वेषां पूर्वजैः धृता वर्तते। अतः परंपरा प्राप्तत्वात् अत्र संशीतेः लेशोपि नास्ति। सैषा ह्युपनिषद ब्राह्मी पूर्वेषां पूर्वजैः धृता। अस्माकं ये पूर्वजाः तेषामपि पूर्वजैः सनक सनंदन प्रभृतिभिः धृता वर्तते। अतः एषः वैदिकः सिद्धान्तः तं सिद्धान्तं यः श्रद्धया धारयेत् स अकिंचनः भवति। किंचन मायिकः पदार्थः, मायिकाः उपाधयः न भवन्ति। अकिंचनः सन् सर्वोपाधिरहितः सन् क्षेमं विन्दति। परमात्मानं
प्राप्नोति मुक्तः भवति इति परमहंसस्य श्रीमतः शुकदेवस्य कथनं वर्तते। सैषा ह्युपनिषद ब्राह्मी पूर्वेषां पूर्वजैः धृता श्रद्धया धारयेत् यस्ताम् यह ताम उपनिषदं श्रद्धया धारयेत् स क्षेमं गच्छेत्। कः तो अकिंचनः यस्य पार्श्वे किंचिदपि न भवति जगतः किंचिदपि वस्तु न भवति स ब्रह्मरूप एव भवति। उपाधिरहितः सन् क्षेमं कल्याणं मोक्षरूपं कल्याणम् एति परमात्मानं प्राप्नोति। अतः अत्र संशयस्य लेशः नास्ति। अग्रे शुकदेवेन उक्तं यत् हे राजन् भवता यः प्रश्नः कृतः वेदानां साक्षात् ब्रह्मणि कथं पर्यवसानं भवति अयं भावत्कः प्रश्नः आद्यः नास्ति। एतादृशः एव प्रश्नः नारदेन नारायणं ऋषिं प्रति कृतः। स नारायण ऋषिः अस्मिन् भारते तपः करोति क्षेमाय कल्याणाय स्वस्थये केषां नृणां समग्राणां मानवानां कल्याणाय नारायणः अस्मिन् भारतवर्षे तपः करोति। यो वै भारतवर्षेऽस्मिन् क्षेमाय स्वस्थये नृणां धर्मज्ञानसमोपेतम् आकल्पात् आस्थितः तपः कल्पादेव आरभ्य नारायण ऋषिः अत्र तपः करोति। तत्रैव नारायण ऋषेः आश्रमे ब्रह्मवादः जातः। तत्र कलापग्रामवासिनः नारायण ऋषिम् अपृच्छन् तत्रैव पर्यटन् नारदः अपि समागतः। अतः हे राजन् यादृशः प्रश्नः त्वया कृतः तादृशः एव प्रश्नः नारायणं प्रति नारदेन कृतः। तत्पश्चात् नारायण ऋषिः उक्तवान् यत् पूर्वं जनलोके पृथिव्या आरभ्य सत्यलोकं यावत् सप्तलोकाः सन्ति। भूः भुवः स्वः महः जनः तपः सत्यम इति। तत्र जनलोके ये ब्रह्मवादिनः ब्रह्मणः मानसपुत्राः सनक सनंदनादयः चत्वारः सन्ति। तज्जनलोके
एतादृशः एव प्रश्नः समुत्थितः। तत्र चत्वारः अपि विद्वांसः आत्मज्ञाः तत्र एकः यदा वक्ता भवति तर्हि अन्ये त्रयः श्रोतारः भवन्ति, शृण्वन्ति। अतः तत्रापि एष प्रश्नः जातः। एवं शुकदेवेन अत्र गाथा उपस्थापिता। गाथा शब्दस्य अर्थः वर्तते इतिहासः। शुकदेवेन उक्तम् अत्र ते वर्णयिष्यामि गाथां नारायणान्विताम्। नारायण संबद्धा या वर्तते गाथा इतिहासः स अयमेव वर्तते। हे राजन्, भवान् मां पृष्टवान्, नारदः नारायणं पृष्टवान्। एवं जनलोके यदा ब्रह्मवादः प्रावर्तत तदा तत्र अपि एष प्रश्नः जातः। तत्र सनन्दनेन उत्तरं प्रत्तं यत् कथं वेदानां श्रुतीनां ब्रह्मणि पर्यवसानं भवति। तत्र वर्तते सनन्दनः उवाच। सनन्दनेन ऋषिणा सनन्दनेन ब्रह्मणः मानसपुत्रेण उच्यते यत् एकदा भगवान् समग्रां सृष्टिं संहृत्य अधिशेष तल्पं शेषशय्यायां शेते स्म। यदा कल्पः अतीतः भगवान् योग निद्राम् आश्रयति स्म, तदा श्रुतयः याः सन्ति, वेदाः ये सन्ति, ते भगवन्तं प्रबोधयन्ति, जागरयन्ति। यथा कश्चित् सम्राट् शयानः भवति, तस्य वन्दिनः तं सम्राजं प्रबोधयन्ति, तथैव एताः श्रुतयः तं बोधयाञ्चक्रुः। अत्र श्लोकः वर्तते स्वसृष्टमिदमापीय शयानं सह शक्तिभिः तदन्ते बोधयाञ्चक्रुः तल्लिङ्गैः श्रुतयः परम्। तल्लिङ्गैः लिङ्गैः तस्य परमात्मनः प्रतिपादकैः वाक्यैः श्रुतयः बोधयाञ्चक्रुः। यथा शयानं सम्राजं वन्दिनः तत्पराक्रमैः प्रत्यूषे प्रातः काले अभ्यत्य शुश्लोकैः बोधयन्ति अनुजीविनः। वन्दिनः अनुजीविनः सेवकाः यथा कंचन सम्राजं प्रबोधयन्ति तथैव श्रुतयः प्रबोधयाञ्चक्रुः। सनन्दनेन एतत् उच्यते। तो श्रुतयः
प्रबोधयाञ्चक्रुः एषा वर्तते भूमिका कि एषः प्रश्नः कृतः स नारदेन नारायणं प्रति कृतः। एतादृशः एव प्रश्नः जनलोके कृतः यस्य उत्तरं सनन्दनेन दीयते। सनन्दनः वदति यत् स्वकीयां समग्रां सृष्टिम् आपीय आसमन्तात् पीत्वा स्वकुक्षीकृत्य संहृत्य स्वशक्तिभिः संहृत्य स्वशक्तिभिः सह शयानं परमात्मानं श्रुतयः बोधयाञ्चक्रे बोधयाञ्चक्रुः बोधयामासतुः प्रबोधयामाशुः। तत्र श्रुतयः ऊचुः इत्यस्मात् वेदस्तुतिः चलति। अतः पदपदार्थ विचारः विधीयते। श्रुतय ऊचुः श्रुतिः इति ह्रस्वेकारान्तः स्त्रीलिङ्गः शब्दः। तस्य प्रथमाया बहुवचनं श्रुतयः। बहुवचने जस् प्रत्ययः भवति, अतः श्रुतयस्। अग्रे अस्ति, अग्रे वर्तते ऊचुः। श्रुतयः ऊचुः। तो श्रुतयस् इति सकारस्य स्थाने ऋत्वं भवति इति विदन्ति एव सर्वे। तो श्रुत यर ऊ तदनन्तरं रेफस्य स्थाने भो भगो अघो अपूर्वस्य इति सूत्रेण यकारः भवति। लोपः साकल्यस्य इत्यनेन यकारस्य लोपः भवति। तर्हि श्रुतय ऊचुः यकार लोपस्य असिद्धत्वात् अत्र पुनः संधिः न भवति। अस्य अर्थः श्रुतयः ऊचुः कथयामाशुः। ब्रूय व्यक्तायां वाची धातुः वर्तते। तस्य लिट् लकारे प्रथम पुरुषस्य बहुवचने रूपं भवति ऊचुः। उवाच ऊचतुः ऊचुः। श्रुतयः कथयामाशुः। श्रुतयः कथितवत्यः किल इत्यर्थः। तो श्रुतयः किम ऊचुः। अग्रे वर्तते श्रुतिभिः कृता भगवतः स्तुतिः। तत्र स्तुतौ प्रयुज्यमानानि पद्यानि नरकुटकच्छन्दसि सन्ति। नरकुटकच्छन्दसि सप्तमे अक्षरे दशमे अक्षरे च यतिः भवति। अत्र नगनः जगनः भगनः जगनः जगनः लघुः जगनः लघुः गुरुः इति प्रक्रिया वर्तते। नरकुटक छंदसि एवं सप्तमे दशमे च यतिः। तत्र प्रथमः श्लोकः वर्तते जय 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 जहि अजाम अजित दोष गृभीत गुणाम त्वमसि यदात्मना समवरुद्ध समस्त भगः।
अगजगदोकसाम् अखिलशक्त्यवबोधकते क्वचिदजयात्मना च चरतोऽनुचरन्निगमः जय जय जह्यजाम् अजितदोषगृभीतगुणाम् त्वमसि यदात्मना समवरुद्धसमस्तभगः अगजगदोकसाम् अखिलशक्त्यवबोधकते क्वचिदजयात्मना चरतोऽनुचरन्निगमः। अत्र जय जय जी धातुः अस्ति। जी जये जी अभिभवे इति द्विधा धातुः वर्तते। जी जये उत्कर्षबोधकः वर्तते। तस्य धातोः लोट्लकारस्य मध्यम पुरुषस्य एकवचनं भवति जय। तो जय जय इति द्वित्वम् अत्र वर्तते पदस्य। विप्सायाम् आदरार्थे वा द्वित्वम् अस्ति। तो जय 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 शब्दस्य अर्थः उत्कृष्टो भव, उत्कर्षम् आविष्कुरु। योग निद्रायां भवान् अस्ति, त्वं योग निद्रायां वर्तसे, अतः त्वं स्वकीयम् उत्कर्षं योग निद्रां विहाय प्रकटीकुरु इत्यर्थः जय जय इति। अग्रे वर्तते पदच्छेदः भविष्यति जहि अजाम अजित। जहि अजाम अत्र यणसन्धि अस्ति। हण धातुः हन हिंसा गत्योः इति हन धातुः वर्तते। तस्य जहि इति लोट्लकारस्य प्रथम पुरुषस्य एकवचनं वर्तते। अतः हन धातोः अर्थः जहि हिंसां कुरु, मारय इत्यपि अर्थः। गच्छ इत्यपि अर्थः। किंतु जी धातोः हन धातोः गतिरूपः अर्थः प्रसिद्धः नास्ति। अजित यः केनापि जितः वशीकृतः स जित इति उच्यते। और न केनापि जितः इति अजितः। अजितः इति अजित इति अकारान्तः शब्दः तस्य संबुद्धौ रूपं वर्तते अजित। हे केनापि अपराजित इत्यर्थः। अग्रे वर्तते दोषगृभीत गुणाम्। इदं समस्तं पदं दोषगृभीत गुण इति त्रिभिः पदैः निर्मितम्। अत्र वर्तते बहुव्रीहि समासः। स्त्रीलिङ्गः अयम् अत्र शब्दः। द्वितीयायाः एकवचनान्तश्च। अस्य विग्रहः वर्तते दोषाय गृहीताः गुणाः यया सा दोषगृहीत गुणा बहुव्रीहि समासः। अत्र ग्रह धातोः हकारस्य स्थाने भकारः भवति
वेदे तथा भवति छान्दसः अयं प्रयोगः वर्तते तर्हि ह्रीग्रहोः भस्छन्दसि छन्दसि ह्रीधातोः हकारस्य ग्रहधातोः भकारस्य च स्थाने हकारस्य च स्थाने भ भवति। तो गृहीत शब्दः वर्तते गृहीत इति उक्तम्। अत्र दोष शब्दस्य अर्थः वर्तते दोषः। अत्र दोषः अस्ति जीवस्वरूपस्य आवरणम्। इदं विशेषणं वर्तते अजाम इत्यस्य। तो जहि अजाम इत्यत्र अजाम इति पदं मया त्यक्तम्। अत्र अजा शब्दः वर्तते। अजा शब्दस्य अत्र अर्थः वर्तते माया। तो मायां जहि माया अस्ति तस्याः विशेषणं वर्तते दोषगृभीत गुणा। तो दोषाय मने जीवानां चिदानन्दस्वरूपस्य आवरणम् एव वर्तते दोषः। तस्य दोषाय गृहीताः गुणाः मने सत्वरजस तमोरूपाः गुणाः यया सा दोषगृभीत गुणा ताम दोषगृभीत गुणाम। अग्रे अस्ति त्वं युष्मत् शब्दस्य रूपम् एतत् प्रथमान्तं वर्तते त्वं युवाम् इति सर्वे विदन्ति एव। त्वम् असि असि अस् धातोः लट् लकारे मध्यम पुरुषस्य एकवचने रूपं भवति असि। अस्ति स्तः सन्ति असि। यत् तो यत् शब्दः वर्तते यस्मात् इति अर्थः वर्तते आत्मना। आत्मन शब्दस्य तृतीयान्तम् एतत् रूपं वर्तते। अग्रे वर्तते समवरुद्ध समस्त भगः। सम उपसर्गः औ उपसर्गः अत्र रुध धातुः ततः त प्रत्ययः। तर्हि और समस्त शब्दस्य अर्थः भवति समग्रः संपूर्णः। भग शब्दस्य अत्र वर्तते ऐश्वर्यम्। भग शब्दस्य ऐश्वर्यम् अर्थः तत्र विष्णुपुराणे प्रतिपादितं वर्तते। भग शब्दस्य अर्थः ऐश्वर्यस्य समग्रस्य धर्मस्य यशसः श्रियः ज्ञान वैराग्ययोश्चैव सन्नाम भग इति रणा। तर्हि बहुव्रीहि समासः अत्र कर्तव्यः। समवरुद्धः पूर्वमेवं कर्तव्यः समस्ताः भगाः समस्त भगाः समवरुद्धाः समस्त भगाः येन सह समवरुद्ध समग्र भगः। अर्थात यस्मिन् समग्राः भग शब्दवाच्याः ऐश्वर्यादयः गुणाः सन्ति स वर्तते समस्त भगः। अग्रे वर्तते अगजगदोकसाम्। अगः न गच्छति इति अगः। तो अगः अत्र वर्तते जड़ः। जगत् इति शब्देन जः यंगम्यते कुटिलं गच्छति स जगत्। अत्र किंतु अत्र जगत् शब्दस्य अर्थः वर्तते चेतनः। तर्हि अस्य अर्थः वर्तते वोकस शब्दः अस्ति। तो वोकस शब्दस्य अर्थः भवति वस्तुतः गृहम्। वोकः वोकसी वोकांसी
इति रूपं भवति। तदा अत्र ओकस शब्दस्य अर्थः यत्र शरीरं कृतं वर्तते। शरीरम् अपि जीवात्मनः गृहं भवति। अतः अगजगदोकशाम् इत्यस्य विग्रहः भविष्यति अगानि अर्थात स्थावराणि जडानि जगन्ति जंगमानि च ओकांसि शरीराणि येषाम ते अगजगदोकशः। मने जीवाः ये सन्ति तेषां जीवानां केषाञ्चित् जीवानां शरीरं वर्तते अगम अर्थात जडम वस्तु। यथा वृक्षादयः सन्ति तब वृक्ष रूपम शरीरम अगम वर्तते, किंतु तत्रापि अस्ति जीवः। तब वृक्षादयः सन्ति अगौकशः, अगौकशः ते सन्ति। एवं जंगमं येषां शरीरं वर्तते ते मनुष्याः पशवश्च जंगम शरीराः भवन्ति। अतः अगानि मने स्थावराणि वृक्षादीनि एवं च जगन्ति मानवादि रूपाणि ओकांसी अर्थात शरीराणि सन्ति येषां तेषां जीवानां। तो अगजगदोकशाम् इत्यस्य अर्थः जातः स्थावर शरीराः जंगम शरीराश्च जीवाः। एवं अगजगदोकशाम् अग्रे वर्तते अखिल शक्ति अवबोधक। अखिल शक्ति अवबोधक अत्र यन संधि वर्तते। तो अखिलाश्च अखिल शब्दस्य अर्थः भवति समग्रः निखिलः। तो अखिलाश्च इमाः शक्तयः अखिल शक्तयः। अखिल शब्दः अत्र विशेषणं वर्तते, शक्ति शब्दः विशेष्यः वर्तते, अतः कर्मधारय समासः। तो अखिलाश्च इमे शक्तयः अखिल शक्तयः। तासाम अखिल शक्तीनाम अवबोधकः। अव उपसर्गः बुध धातुः ततः नवुल प्रत्ययः अवबोधकः। तो अखिलानां शक्तीनां अवबोधकः यः सर्वासां शक्तीनां उद्बोधकः भवति। यस्य कृपया शक्तेः जागरणं भवति। तो अखिलाश्च इमाः या शक्तयः तासां शक्तीनां अवबोधक इति संबुध्यन्तं पदं वर्तते। अथवा अयमपि विग्रहः कर्तुं शक्यते। अखिलाः ये सन्ति जीवाः तेषां अखिलानां जीवानां शक्तेः अवबोधक। समग्राणां जीवानां या शक्तिः वर्तते, जीवेषु या शक्तिः वर्तते, तस्याः शक्तेः अवबोधक जागरणकर्ता प्रबोधक इत्यर्थः वर्तते। ते इति युष्मत् शब्दस्य वर्तते षष्ठ्याः एकवचनं। युष्मत् शब्दस्य द्वितीयायां चतुर्थ्यां षष्ठ्यां च
द्वे द्वे रूपे भवतः तत्ते क्वचित् चित् इति अव्ययं वर्तते, क्व इत्यपि अव्ययं वर्तते। किम शब्दात् अत् प्रत्ययः भवति, किम शब्दस्य कु आदेशः भवति, क्वाति अति प्रत्यये परे किमः कु आदेशः भवति, तो क्व चित् इति तत्र अव्ययं वर्तते, तो क्वचित् अस्य अर्थः वर्तते कुत्रचित्। अग्रे वर्तते, अग्रे अस्ति अजयात्मना। अजयात्मना अजा शब्दस्य अर्थः माया इति पूर्वं प्रतिपादितं। तर्हि अजया मायया च चरतः, अजाजा वर्तते माया, तो अजा शब्दस्य अत्र तृतीयान्तम् एतत् रूपं वर्तते। चरतः च इति निपातः, चरतः चर धातु अस्ति, अतः षष्ठ्यन्तं पदं सत्री प्रत्ययान्तं वर्तते चरतः। अनुचरेत निगमः, अनु उपसर्गः पुनः चर धातु, तो अनुचरेत इति विधिलिंग लकारस्य रूपं वर्तते। अनुगमनं कुर्यात्, अनुचरेत अनुगच्छेत इति वर्तते अर्थः। अग्रिमं पद्यं वर्तते निगमः। निगम शब्दस्य अर्थः वर्तते वेदः। एवं एतावन्ति पदानि यत्र सन्ति तत्र अद्य एषां पदानां सामान्येन अत्र अर्थः प्रतिपादितः। पुनः अग्रिमे दिने अस्य पद्यस्य यः वाक्यार्थः तस्य विषये विचारः करिष्यते। एवं वेदस्तुतेः अयं प्रथमः नरकुटक छन्दसि बद्धः श्लोकः अस्ति। तो जय जय जहि अजाम अजित दोष गृभीत गुणाम त्वमसि यदात्मना समवरुद्ध समस्त भगः अगजगदोकसाम अखिल शक्त्यवबोधक ते क्वचिदजयात्मना चरतोऽनुचरन्निगमः इति प्रथमं एतत् पद्यं वर्तते। एतद् विषये श्वः विचारयिष्यते, अस्य वाक्यार्थः विचारयिष्यते। अद्य एतावदेव उक्त्वा विरम्यते। ओम शान्ति शान्ति शान्ति।